Subscribe and share my channel Sudarsana. శ్రీరామాష్టకము. భజే విశేష సుందరం సమస్త పాపఖండనం స్వభక్త చిత్తరంజనం సదైవ రామమద్వయం జటాకలాపశోభితం సమస్త పాపనాశకం స్వభక్త భీతిభంజనం భజేహ రామమద్వయం निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह राममद्वयं सदा प्रपञ्चकल्पितं ह्यनामरूपवास्तवं निराकृतिं निरामयं भजेह राममद्वयम् निष्प्रपञ्च निर्विकल्प निर्मलं निरामयं चिदेकरूपसंततं भजेह राममद्वयम् भवाब्धिभूतरूपकं ह्यशेषदेहकल्पितं गुणाकरं कृपाकरं भजेह राममद्वयम् महासुवाक्यबोधकैर्विराजमानवापदैः परं च ब्रह्मव्यापकं भजेह राममद्वयम् शिवप्रदं सुखप्रदं भवच्चिदं भ्रमापहं विराजमानदैसिकं भजेह राममद्वयम् रामाष्टकं पठन्ति यः सुखदं सुपुण्यं व्यासेन भाषितमिदं शृणुते मनुष्यः विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम् इति श्रीव्यासप्रोक्त श्रीरामाष्टकं सम्पूर्णम्. Subscribe and share my channel Sudarsana.